ब्रह्मणो वेदामृतेनावृतां पुरीं तस्मै ब्रह्मज ब्रह्मा च आयुःकीर्तिं प्रजां ददुः भागधेयेनैवैनं प्रणेति ब्राह्मण आऋषेयमुद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति यावतीर्वै देवतास्ताः सर्वा वेदविधिब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवे नमस्कुर्यान्नाश्लीलङ्कीर्तये एता एव देवताः प्रीणाति पर्याप्त्य अनन्तरायाय सर्वस्तोमोतिरात्रमुत्तममाद्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति शतं जीवशरदो वर्धमानैत्यपि निगमो भवति शतमिति शतं दीर्घमायुर्मरुतेना वर्धयन्ति शतमेवमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः अग्नेयस्मिन् यशतेमवर्पयेन्द्रावतीमपतिदीमिहावः अयं मूर्धा परमेष्ठे सुवर्चाः समानानामुत्तमश्लोकोऽस्तु आयुर्दाग्नेहविशोदिषाणो घृतप्रतीको हृदयो निरेधि घृतं वीत्वा मधुचारुगव्यं पितेव पुत्रमपि रक्षदादिमम् ॐ नमस्ताराय ताराय नमो नमस्ताराय नमो नमस्ताराय नमो नमस्ताराय नमः ताराय नमो नमस्ताराय ताराय नमः शम्भवे शम्भवे नमस्ताराय ताराय नमः शम्भवे नमः शम्भवे शम्भवे नमो नमः शम्भवे तत् शम्भवे नमो नमः शम्भवे च शम्भवे च शम्भवे शम्भवे च मयो भवे च शम्भवे शम्भवे च मयो भवे शम्भव इति शम्भवे च मयो भवे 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 च नमो नमश्च मयो भवे च नमः मयो भव इति मयः भवे च नमो नमश्च नमः शङ्कराय शङ्कराय नमश्च नमः शङ्कराय नमः शङ्कराय शङ्कराय नमो नमः शङ्कराय शङ्कराय नमो नमः शङ्कराय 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 मयस्कराय मयस्कराय शङ्कराय शङ्कराय मयस्कराय शङ्करायेति शङ्कराय च मयस्कराय मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय मयस्कराय च नमो नमश्च मयस्कराय मयस्कराय च नमः मयस्करायेति मयः कराय च नमो नमश्च नमः शिवाय शिवाय नमश्च नमः शिवाय शिवाय नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय च शिवाय शिवाय च शिवतराय शिवतराय च शिवाय शिवाय च शिवतराय च शिवतराय शिवतराय च शिवतराय च शिवतराय च शिवतराय च शिवतराय च शिवतराय शिवतराय च नमो नमश्च शिवतराय शिवतराय च नमः शिवतरायेति शिवाय च नमो नमश्च नमस्तेथ्याय तेथ्याय नमश्च नमस्तेथ्याय श्रियमेवावरुन्धे शीते वाते पुनन्निवेत्याः क्षेमो वै राष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे शतमानं भवति शतायुः पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति सत्यास्समनासुन्दरिमहान्तो न गृह्णन्तो तथास्तु यजमानस्य वेदोक्तपरिपूर्णआयुष्याभिवृद्धिर्भूयात् महान्तो न गृह्णन्तु आचार्यश्रीमहामङ्गलप्रसुप्तश्रीमानामङ्गलराज हवनसकलसम्पूर्णफलावाप्तिर्भूयात् महान्तो न गृह्णन्तु यजमानस्य भूदानकल्पोत्पसकलसम्पूर्णफलावाप्तिद्वारा विजय दुर्गादेव्याः सम्पूर्णमनुग्रहप्रसादसिद्धिरस्तु सत्या एता आश्वस्तु सत्याः सन्तु यजमानस्य कामाः नमो महत्यो नमो भगेभ्यो नमो नमो नमः ममात्याय पुष्पंसराक्षेदाः परायै नमः मम प्रसन्नानि भवन्तु